देवी नारायणीयं दशकं 47। पुरा हरिस्त्वां किल सात्विकेन प्रसादयामास मखेन देवी सुरेषु तं श्रेष्ठतमं च कर्ध स तेन सर्वत्र बभूव पूज्यः। अधर्मवृद्धिश्च यदा त्रिलोके धर्मक्षयश्चापि तथा भवत्य। धर्मं समुद्धर्तुमधर्ममृद्धं माष्टुं च देव्येश नियुज्यते हि स ईड्यते सर्वत एव सर्वैः पत्न्या च भूतैश्च समं गिरीशः। इळावृते अपूरुषसन्निधाने सङ्कर्षणाख्यं भजते मुरारिं तमेव भद्रश्रवसो हयास्यं भद्राश्ववर्षे मुनयस्तुवन्ति। प्रह्लाद उच्चैर्हरिवर्षवासी विश्वार्तिशान्त्यै नृहरिं च नौति। श्रीकेतुमाले खलु कामरूपं तं रम्यके मत्स्यतनुं मनुश्च हिरण्मये कूर्मशरीरभाजं स्तुवन्ति नारायणमर्यमा च। महावराहं कुरुषूतरेषु भूराघवं किं पुरुषे हनुमान् तं नारदो भारतवर्षवर्ति नरं च नारायणमाश्रयन्ते। सत्कर्मभूमिर्भरतस्य राज्यं सन्त्यत्र वैकुण्ठकथैकसक्तः। तीर्थानि पुण्याश्रमपर्वताश्च जन्मात्रदेवा स्पृहयन्त्यजस्रम्। प्रह्लादपौत्रः सुतलाधिवासः सुरक्षितश्चात्मनिवेदनेन वार्धक्यरोगक्लमभीतिमुक्तो महाबलिर्वामनमेव नौति। सहस्रशीर्षा शिरसा ददक्ष्मां हलिहरेस्तामसमूर्ति आर्यैः संस्तूयमानः सह नागकन्यैः पातालमूले च सलीलमास्ते। विचित्ररूपं जगतां हिताय सर्वैः स्तुवन्त्यच्युतमिद्धभक्त्या। एनं कुरु त्वं वरदानदक्षं मातः कृपाद्रे वरदे नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।